हरिवो मेदिनं वा आयुष्यं वर्चस्यं राजस्पोहनोद्धीतम् इदं हिरण्यं वर्चस्वभिरे राजानि सदादिमाम् उच्चैर्वाजिवृतनाशात् सभासाहं धनञ्जयम् सर्वासमग्रारुद्धयो हिरण्येऽस्मिन् समाहिताः नमहं हिरण्यस्य पितुर्मानेव जग्रभ तेन मां सूर्यत्वदमकरं पूरुषप्रियम् सम्राजं च विराजं च वृष्टिर्या च मे ध्रुवा लक्ष्मीराष्ट्रस्य यामुखे तजामामिन्द्रसंसृज अर्णे प्रजातं पर्यद्धिरण्यममृतं यज्ञे अधिमत्येषु येन त्वेदसैयेन वर्हति जरामृत्युर्भवति यो विभक्ति यद्वेदराजा वरुणो यदु देवी सरस्वती इन्द्रो यद्वृत्रः वेदतं देवच्च सहायुधे नक्षांसि न पिशाचाश्चरन्ति देवानामोजः प्रथमदम् एतत् यो विभक्तिलाक्षायणाहिरण्यं स देवेषु गृणते दीर्घमायुस्तमानुष्येषु गृणते दीर्घमायुः यावद्नन्दाक्षायणाहिरण्यं सदानीकाय समनस्य माना अन्नाबध्नामि शतधारदायायुष्मान् जगदक्षर्यथा तत् दुर्लभं मधुमत्सुवर्णं धनञ्जयं धरुणं धारयिष्णो ऋणक्तपद्मानधरांश्च गण्डदारोहमां महते सौभगाय यं मा गुरुदेवेषु प्रियं राजसु मा गुरु प्रियं विश्वेषु गोत्रेषु महीधेहि रुचारूपम् अग्निर्येन विराजति सूर्यो येन विराजति विराज्येयैनाजति तेनास्मान् ब्रह्मणत्वदे विराजसमिधं कुरु नाददासीत् नो ददासीत् तदानीन्नासीत् प्रजो नो मा परोयत् मा परीवः पुरकस्य धर्मन्नं भक्तिमासीत् दहनं गभीरम् अमृत्यरासीदमृतन्न दर्हिनरात्या अन्नमासीत् प्रकेतः आनीतवातं स्वदयातदेकं तस्माद्भाग्यन्न परः किञ्चन स आसीत् तमसा गूढमध्ये प्रकेतं सलिलं सर्वमादिदम् मुच्येनाभ्यपीहितं यदासीत् तपस्तं महिनाजायतैकम् कामस्तदग्रे समवर्तताधिमनसोरेदः प्रथमं यदासीत् ततो बन्धुमसति निलबिन्दं हृदिप्रतीक्ष्याः कवयो मनीषा यस्तीनो विततो नस्तिरे रामदस्ति दासी वरिष्ठिदासी
सोधा आसन् महिमान आसन् सदा अवस्थात्रयदिक्फलस्ताद् को अद्भावेदक इह प्रवोचत् कुतः जाता कुतरियं विदृष्टिः अर्वादेवा अस्य विसर्जनेनाथा को वेदयत आबभूव इयं विदृष्टिर्यत आबभूव यदि वा दधे यदि वा न यो अस्याध्यक्षः परमेभ्यो मन्सो अङ्गवेद यदि वा न वेद यो यज्ञो विश्वतस्कन्धो विस्ततयेकशतं देवकर्मेभिराजतः इमेव यन्ति पितरो य आययोः प्रमया प्रमयेत्याः सते तते मान्येनं जनतमुक्रीडत्ति बुभान् विदत्ते अधिनाके अस्मिन् इमे मयूखाबुभसेदुरोसदस्तामालिकस्तसदान्योतवे आसीत् प्रमात्रतिमाकिन्निदानमाद्यं किमासीत् परिदिक्त आसीत् छन्दः किमासीत् प्रमोघं किमुत्थं यद्देवा देवमयजन्त विश्वे अग्नेर्गायत्यभवत्सयद्घोष्णिहाया सविता सम्बभूव सोमाभुक्तेर्महस्वान् बृहस्पतेर्बृहतीवाचमावत् इरान् वित्तावनूनयोरभिश्रीरिन्द्रस्य दृष्टदिगभागो अन्नाः विश्वान् देवान् जगत्याभिमे सकन चाग्रवर्षयो मनुष्याः आकृत्वेतेन ऋषयो मनुष्याः यज्ञे जाते पितरो नः पुराणे पश्यन्मन्ये मनसा चक्षसा तान्यैमं यज्ञमयजन्तपूर्वे सकस्तोमासरछन्दस आवृतस्तः प्रमार्षयस्वप्तदेव्याः पूर्वे मां पन्थामनुयस्य धीरा अन्वाले विलेरत्यो नरस्मीन् अप्राच इन्द्रविश्वान्नमित्रान्नपापाचो अभिभूतेऽनुदस्व अपोदीचो अपसूराधरा च गुरौ यथा तमसं मन्मदेम उभिधङ्गयवमन्तो यवं यद्यथा ताञ्जनुपूर्वं वियूय इहेहैनान् प्रणिभोजनानि एव ईशो नमो वेत्तिर्नजन्मो जातमस्तिनोदस्नवो विविधे सङ्गमेषु गम्यन्त इन्द्रं सख्याय विप्राः स्वायन्तो वृषणं भाजयन्तः गुणं राममश्चिनानमूचा वासुदेशजाः विपानासु भस्पतीन्द्रं कर्म स्वावतम् पुत्रमेव पितराः भस्मिनोभेन्द्रावधुक्ताव्यैर्दंसनाभिः
यत्सुरामं यपीवत्सजेभिः सरस्वती त्वामघमन्नभिप्नके इन्द्रस्वक्रामास्त्वभावोभिः सुमृळीको भवतु विश्ववेदाः बाधतान्त्रेषो अभयं कृणोतु सुवीर्यस्य पदयस्याम वयं सोमतौ यज्ञयस्यापि भद्रेदौ मनसे स्याम प्रसुत्रामास्वभा इन्द्रो अस्मे आराचिद्वेढस्तमदुर्योयोतु ीजानमिद्रोर्गोत्तारजुलीजानं भूमिरभिप्रभूषणि ईजानं देवाभस्तिनाभविसुम्नैरवर्धताम् आवां मित्रावरुणाधारयक्षीति मेवि तत्त्वता यजामसि प्राणाय सख्यैरभिष्टामरक्षसाः अधाः चिन्नुयद्विधीषामहे वामभिप्रियं प्रेम्णः पत्यमानाः तद्वान् वायत्पुष्यजिरेऽग्नः संवारन्नकीरस्य मघानि सामन्यो आसुरसूयनद्योस्त्वं विश्वेषां करुणासि राजा मोद्धारकस्य चाकन्नैतापतेन सान्द्रकभृक् अस्मिन् श्रे एतत्सकाभूतलेनो हिते मित्रे निगतान् हन्ति वीरान् अवोर्वायद्धास्तनोष्वः प्रियासु यज्ञियास्वर्वा योर्हि माताभिर्विचेतसाद्यो नभो विपजसा बुभूतनि अवप्रियादिदिष्टनसूनो लिलिप्तरश्मिभिः इमं जप्नराजामसीदतं तिष्ठद्रधन्नदूर्भदं वनर्षदम् तानः कनो गजन्तीर्निमेधस्तत्ते अम्भसस्तु मेधस्तत्ते अम्भसः रोष्वस्मे पुरो रथमिन्द्राय सूषमर्चत अधीके चिदुलोककृत्सङ्गे समर्चो यत्सहास्माकम् ओधितोधितानभन्तामन्यकेनाम् जाता अधिकन्धसो त्वं सिन्धो नवासुयोधरातो अहन्नहिम् शत्रुनिन्दयज्ञे विश्वम् पुष्यशिवार्यं परिष्पदामहेन भन्तामन्यकेनाम् जाता अधिकन्धसो विश्वा अरातयो यो न सन्तनो धियाः अस्तासि सत्त्वामेव तं यो न इन्द्रजिघां सदियाते रातिर्दतिर्वसुनमन्तामन्यकेषां जाता अधितन्वसु यो न इन्द्राभितो जनो वृथायुधादिते सति अधस्वतं तमीं कृतिविबाधो हसिता दहिर्नभन्तामन्यकेषां जाता अधिधन्वसु यो न इन्द्राभिता सदिसनाभिर्यश्च निष्ट्याः अवदस्य बलं
महीवज्यो न धर्मनालभन्तामन्यकेशान्याका अधिधन्वसो भयमिन्द्रत्वायवस्य केतमारभामहे ऋतस्य नः पसा नयाति विश्वानि दुरितानभन्तामन्यकेशान्याका अधिधन्वसो अस्मभ्यं सत्त्वमिन्द्रतां चिक्षयादो भ्राते प्रतिवरम् चरित्रे अच्छिद्रोऽग्निवयत्यसानसहस्रधारापयसा महीयोः यदिन्द्ररोदसी आपक्रासोषायीव महान्तम् कामहीनां सम्राजम् चर्षणीनाम् देवी जनित्ययी जनद्भद्रा जनित्ययी अवस्मदुर्गणा यतो मर्तश्च तनुः स्थिरम् अधस्मदम् समीन्द्रधियो अस्मा आयुधे सति देवी जनित्ययी जनद्भद्रा जनित्ययी जनत् अवत्या बृहतीर्षो विश्वश्चन्द्रामित्रहन् सतीविश्वक्रधूर्निहेन्द्रविश्वाभिरोतिभिर्देवी जनित्ययी जनद्भद्रा जनित्ययी जनत् अभयत्वं सदक्रधमिन्द्रविश्वानि धूनुषे यिन्दसुन्वते स चासहस्रिणी विरोतिभिर्देवी जनित्ययी जनद्भद्रा जनित्ययी जनत् अवस्वेदायि भाभितो विष्णक्पतन्तु विद्यवाः पूर्वायायि वदन्तभोज्या अस्मदे जलुन्मतिर्देवी जनित्ययी जनद्भद्रा जनित्ययी जनत् दीर्घं कुशं यथा सत्यं विभर्षिमन्तुमः पूर्वेण मनवन्तराजो भजान्यथायमो देवी जनित्ययी जनद्भद्रा जनित्ययी जनत् न कीर्तेवामिनीमसि न किरायो भजामसि मन्त्रस्मृत्यम् चरामसि कक्षेभिरभिनक्ताभिसम्प्रभामहे यस्मिन् वृक्षे सुफलादे देवैः संविदते जमः अत्रानो विश्वतिः पिता पुराणाम् अनुवेलति प्राणानुवेलम् तं तरन्तं पापयामुजा भूयन्नभ्यदागतं तस्माऽस्मृहयं पुनः यङ्कुमारनभं प्रथमचक्रं मनसा कृणोः एकेशायस्ततप्राञ्चमवश्चन्नयीजिप्रसि यङ्कुमारप्रावर्तयो रथं विप्रेभ्यस्पति तं सामानुप्रावर्तनसमितो नाव्याहीतम् कुमारमजलयद्रथङ्को निरावर्तयत् अस्मित्तदत्यनो ब्रूयादनुजेयी यथा भवदनुजेयी ततो अग्रमजायत पुरस्ताद्बुद्धागतः पश्चान्निरजनं कृतम्
यमस्य साधनं देवमानं यदुच्यते यमस्य संयते नालीलयं गीर्भिः परिष्कृतः केश्याग्निं केशीभिषं केशीभिभर्तिरोदसी केशीभिष्टं सदृशे केशीनं ज्योतिरुच्यते न यो वातरसनाः संगाः वसते मलाः वातस्यानुध्याजिं यन्ति यद्देवासो अभिक्षत उन्मादिता मौने येन वाता आगस्तिमा वयम् अजीवेदस्माकं यूयं मर्तासो अभिपश्यत अन्तरिक्षेण पतति विश्वा रूपावचाकसत् यद्देवस्य देवस्य रुद्रत्याय सखाहितः वादस्यास्त्रो भायोस्सखातो देवेशीतो मुनिः भौतमुद्रावाक्षे दियश्च पूर्वमुतापरः गन्धर्वाणां मृगाणां चरणे चरन् केशीकेतश्च विद्वान् सखास्वादुर्मदिन्दमः वायुरस्मामुपामन्सत्तिनष्टिष्माकुनन्नमा येषि विषस्यपात्रेण यद्युक्तेनाविवत्सः उददेवा अवहितं देवा यथा पुनः उदागस्तदृशं देवा देवा जीवयथा पुनः वाविमौ वातौ वात आसिन्धोरापरावताः रक्षं ते अन्य आवादुपरान्यो वादु यद्रवाः आवातवाहि भेषजं विवातवाहि यद्रवाः वंहि विश्वभेषजो देवानां दूतयीयसे आत्मागमं सन्तादिभिरसो अरिष्टतादिभिः रक्षं ते भद्रमाभार्भं परायक्ष्मं सुवामिते कायं तामिरदेवास्तायतां मरुतां गणः कायं तां विश्वा भूतानि यथा यमरपासत् भेषजीरामो अमीभचातनीः आपः सर्वस्य भेषजीस्तास्ते गण्वन्तु भेषजम् हस्ताभ्यां दशशाखाभ्यां जिह्वा वाचः पुरोगवी अनामयत्नुभ्यां वाताभ्यां तोपस्पृशामसि सख्येषु वह्नाजरतं वह्नाभ्याधर्जरुर्वरम् यत्रादशस्यं मृषसो ऋणन्नपः पुत्सायमन्मन्मह्यश्च संशयाः भवादृशस्वञ्जयो गिरीनुजाजगुस्रामवीरो मधुप्रियम्
अवर्धयो बलिनो अर्चनं दशासूर्यऋतजा गिरा विसूर्यो मध्ये अमुषद्रथम् दिवो विदग्धासाय प्रतिमानमार्याः विक्रोरसूरस्य मानिन इन्द्रोऽस्यास्य कृपास्कना दृष्टानि लिखितो यास्कन्निधिं देवान्नदयास्याः मासे वसूर्यो वसूर्यमाददेशनादस्सत्त्वं अयद्धतेनो विद्वा विभिन्नतादद्रत्वादुज्जालिकेतते इन्द्रस्य वज्रादविभेदविष्णसहस्राक्रामच्छम् दूरदाः एताच्चाते दुर्जानि केवलायते कयेकमकृणोरयज्ञम् मातां विहानमददाधित्य वित्वजा विभिन्नं भरति प्रतिम्बिता सूर्यरश्मिर्हरिवेद पुरस्तात्सविता ज्योतिर्दयाम् अजस्रम् तस्य भूषाप्रसवेयादिविद्वान् सम्पश्यन् विश्वाभुवनानि गोपाः दक्षायेन दिवो मध्य आस्तावक्रिवान् रोदसी अन्तरिक्षम् विश्वाचीरभिचष्टे घृताचीरन्तरापूर्वमपरन्तकेतुम् रायो वृद्धः सङ्गमनो वसूनां विश्वारूपाभिचष्टे सचीभिः देवजीवसविता सत्यधर्मेन्द्रो नतस्थौ नवलेधनानाम् विश्वावसुं सोमगन्धर्वमापोदृशेनाव्यायन् तदन्वैरिन्द्रो रारहासां परिदूर्यस्य परिधीन्द्रमस्यते विश्वावसुरभितन्नो गृणातु दिव्योगम् धर्मो रजसो विमानाः यद्वाघासत्यमुदयन्न विद्मधियो यन्भानो धियलिन्नो अव्याः तस्मीमविन्दच्चरणेन दीनामपावृणो अस्मव्रजानाम् गन्धर्वो अमृतानि वोचलिन्द्रो दक्षं कलीनानादहीना अग्नेतवस्त्रवोपयो मयि भ्राजन्ते अर्चयो विभावसो बृहद्वारो ध्रुवसावाचमुख्या अन्धधाधिधासुरे कवे भगवत्रा शुक्रवत्रा अनूनवत्रा उदीर्णिभानुना पुत्रो मातरा विचरन्नपावजिघ्नक्षिरोदसी बुभे ोज्जोनवाज्जातवेदश्रुतत्रिभर्मन्दस्तधीतिभिर्हितः तेजस्कन्दधर्भूरिभर्पदस्तिक्रोदयो भामजाराः
रज्जन्नग्ने प्रथयस्तजन्मुभिरत्ने रायो अमर्त्य तदर्शदस्य वपुषो विराजसि वृणक्षीशानसिंहम् कर्तारमध्वरस्य प्रचेतसंशयम् सम्राधसोमः राजिम् वामस्य सुभगाम् महीमिषम् दधासि जानसिं प्रयम् दावानम् महिषम् विश्वदर्शनमग्निम् सुम्नाय दधिरे पुरोजनाः उत्पन्नम् सप्रथस्तमन्त्वा विहारे ब्रह्मानुरायुगा अग्ने अत्रावदेहनः प्रत्यङ्गः सुमनाभव नो यच्छ विदस्पदेहनराजिनस्त्वम् नो यच्छत्वर्जवाक्रभगप्रबृहस्पतिः न देवाः क्रोधसूरारायो देवी ददातुमः सोमम् राजानमवसेऽग्निम् वीर्भिर्हवामहे आदित्यान् विष्णुम् सूर्यम् ब्रह्माणम् च बृहस्पतिम् इन्द्रभाजो बृहस्पतिम् जुहवे हवामहे यथा नः सर्वविद्यनः सङ्गत्याम् असत् यमनम् बृहस्पतिमिन्द्रम् दानाय चोदय वासम् विष्णुम् सरस्वतीम् सवितारम् तपादिनम् तन्नो अग्ने अग्निभिर्ब्रह्मा यज्ञम् च वर्धय तन्नो देवताः दये राजो दानाय चोदय अयमग्ने दयिता तेन भूतविदः दस्यूनो नह्या अन्यदस्याप्ययम् भद्रम् हितम् भद्रवरोधमस्तीत आलेहिंसानामपदिज्यमाग्निधि प्रवत्ते अग्ने जनीवापिषो यतस्ताजीवविस्ताभुवनाद्रिञ्जते सप्ताय प्रसारिणन्तनो धियः पुरश्चरन्ति पशुपाजीवत्मनाः उत्तमा उपरि वृणक्षिवप्सद्बहोलग्नकुलपस्य स्वधावः उदखिल्या उर्वराणाम् भवन्ति माते हेतिम् च वीषीम् सुकृधाव यदुत्पदो निपतो यासि वप्सत्पृथगे निप्रगद्धिः वरेणाः यदा ते वातो अनुपाति शोचर्वप्ते भस्मस्रोपपसि प्रभूम तत्यस्यस्येन यो ददृश्येकम् धियानम् बहवो रथासः बाहूयदग्ने अनुमन्वेजानोऽन्यम् त्वत्थानामन्वेषि भूमिम् उत्ते सुष्माजिहतामुत्ते अत्तिरुत्ते अत्ते दलमानस्य वाजाः उच्छन्तस्वरिणमवध्यमानात् भाग्यविस्तेमसवस्तदन्तु अपाभिदन्ययनम् समुद्रस्य निवेशनम् अन्यम् क्रेण श्वेतः पन्थाम् तेन याहि वसामनो
आयने ते परायणे दूर्वारोहन्तु पुष्पिणीः शरदाश्च पुण्डरीकानि समुद्रश्च विभाजिने भद्रन्नो अपि वासयमनः पक्षीवम् रञ्जति पुनारथम् न कृतो नवम् रञ्जितस्वन्नपादिनामरेण भोजमत्नादा रञ्जन्नविष्यदमत्रिञ्जमिष्ठमारजाः वक्राजेषु राशिषासतम् धियाः अधाहिवाम् दिवो न रापुनस्तो वो न विशसे सिते दद्वाम् सुराधसा राजिस्तु मतिरश्मिना आयन्नस्तदने समाधे वर्षसो नरा युवम् भज्युम् समुद्र आरजसः पारयीम् क्षितम् यादवच्छाः पदग्निभिर्नासत्य सातये कृतम् आवाम् सुम्नैः संयोजीवमम् भिष्ठा विश्ववेदसा नमस्ते भूषदम् नरोत्सन्नभिप्युषीरिषाः अयम् जिते अमर्जयिन्दुरत्यो न पच्यते दक्षो विश्वायुर्वेधसे अयमस्मासु काव्यर्भद्रोदास्पदे अयम् विभद्रोद्भगृशनम् मदमृभुर्नकृत्यम् मदम् दृढस्येन जगत्तन आसुस्वासु वंसगः अवधीसेदहि सुवाः तन्तु कर्णः प्रादावतस्येनस्य पुत्र आभरते सतचक्रायुरो वर्तनिः यन्ते सेनश्चारूपमृगम् पदाभरदरुणम् आनमन्धसः येनावयो विकार्याय जीवस येनाजागारबन्धुता देवादरीन्द्र इन्दूना देवेषु सिद्धारया देवहित्यजाः दत्तावयो वितार्याय शुक्रतोऽग्रत्वायमस्मदासुतः इमाङ्कनाम् योषधिम् वीरुधम् बलवत्तमाम् जया सपत्नीम् बाधते जया संविन्दते पतिम् उत्तानवर्णे सुभगे देवजूते सहस्वती सपत्नीम् मे पराधमपतिम् मे केवलम् कुरु उत्तराहमुत्तरमुत्तरे दुत्तराभ्यः तथा सपत्नीया ममाधरा साधराभ्यः नर्यस्या नाम गृह्णाभिनो अस्मिन्द्रमते जने परामेव परापकम् स्वपत्नीम् रमयामसि
अहमद्विदः मानाधत्वमधिता बहिः उभे सरस्वती भूत्वी नमस्तीं मे सहावहै उपदेशां सहमानामभित्वानां सहीयता मामरोक्षते मनो भक्षं गौरी बधावतु पथावारी बधावतु अरण्यान्यरण्यान्यसौम्या प्रेवनस्यसि तथाग्रामन्नपृच्छसि नत्वाभीरीव विन्दति राजवदते यगुपावदिनिच्छिकः आहारिभिरिव धावयन् नरण्यानुर्महीयते उदगावाजिवादन्त्युतवेष्मेव दृश्यते उदोरण्यानि सायं सघनीरिव सज्जति मङ्गैराक्वयदिरा मङ्गैरो अवाधीः तदन्यरण्यां धायवकृक्षगीमन्यते नवारण्यानिर्हन्त्यन्यस्तेन्न विगच्छति स्वादोः फलस्य जग्भय यथा कामन्निपद्यते आञ्जनगन्धिं सुरभिं वह्मन्नामकृषीवलाम् ताहं मृगाणां मातरमरण्यानिवासंसिषम् सत्त्वे दधामि प्रधानाय मन्यवे हन्यद्रष्टं नर्यं विवेरवः हे यत्त्वा भवतो रोदसी अनुरेजते जुष्माद्भिरीजत्रिवः त्वं मायाभिरनवद्यमानिनम् नवश्चतामनदामित्रमद्दयः आविन्नरोहानृणते गमिष्टिसुत्वां विश्वासुभव्यान् सृष्टिषु ऐषु चाकन्धिपुरुहूतसूरिषु वृधासो ये मघवन्नानदुर्मरम् भक्तम् जितोपेतनजे परिष्कृतमेधसादावादि नमः प्रजेधने सयन्नुराजस्तु भृतस्य जागनन्मरं यो अक्षरं ह्यंसिकेतति आवेधो मघवन्ताश्वध्वरो मक्षुभवादम् भरते धनानृभिः वन्दद्धाय महिनान्वेनानपुरुषेभिमघवन् सद्भिराजः तन्नो मित्रो वरुणो न माजी मित्रो न रश्मदयसे विभक्ता विश्वानाथ इन्द्रस्तुमसि दधवां तच्चतुर्विनृङ्गभाजम् आनो भरसुभितं यस्य जागन्मनादनासंयामत्तोताः विश्वस्त्वमिन्द्रजोरजातोदाधीर्विदसूर्येण दक्ष्याः गुहाहिरङ्गुष्टं गूढमत्सुभिर्भृपसि प्रस्नवनेन सोमम् भर्यो भागिरो अभ्यर्थविद्वारीणां यक्षस्वमतिं च दानः
तेऽस्यामयेरनयम् ततोमै रेणोदुग्धम् ततोमभद्रैः इमा ब्रह्मेन्द्रदुग्धम् संधिरानृभ्यो नृणांसूरजवाः हेभिर्भवदक्रदुर्येषु चारन्मुदत्रायस्वगणरभुतस्त्रीन् सुधीरवमिन्द्रधूरवृत्या भूतस्तवदेवेन्यस्यार्कैः आयस्तेजोनिम् कृतवन्तमस्वारूण्यम् अनिम्नैर्द्रवयन्तवक्वाः अमितायम्रैर्पृथिवीमारम् नादस्तम् भने समिताद्यामधृम्भत् अस्त्वमिवादृक्षमन्तरिक्षमसूर्ते बद्धम् सविदासमुद्रम् यत्रासमुद्रस्तभियोऽव्यो नदपान्नवास्तविदातस्य वेद अतो भूरत आबुद्धितं पृथिवी अपथेताम् भक्तेरमन्यत भवत्यजत्रममर्त्यस्य भुवनस्य भूमा सुपर्णो अङ्गदविदुर्गरत्वान् पूर्वो जातस्व उपस्यानुधर्म रामजीवग्रामयोधिरिवास्वान् तास्त्रेव वत्सं सुमनानुहाना अतीरिव जायामभिनोऽन्येतु भक्ता दिवस्तविता विश्ववारः हिरण्यस्तो बद्धविधर्यथा त्वाङ्गिरसो जुक्ते वाजेः अस्मिन् देवास्ताच्चन्नवदेवन्द्रमानस्वमस्येवां सम्प्रति जागराहम् समिद्धश्चित्तमिद्धते देवेभ्यो हव्यवाहन आदित्ये रुद्रैर्वसुभिर्नागहि मृळीकाय नागहि इमं यज्ञमिदं वचो जुजुषाणमुपागहि भक्तादस्त्वामिधान हवामहे मृळीकाय हवामहे वामो जातवेदसं विश्ववारं कृणे धिया अग्ने देवान् आवहन प्रियव्रतान् मृळीकाय प्रियव्रतान् अग्निर्देवो देवानामभवत् पुरोहितोऽग्निं मनुष्या आर्षयस्वमीहिरे अग्निं महोधनसातावहं भूमे मृळीकं धनदातये अग्निरत्रिं भरद्वाजं प्रविष्टिरं प्रावन्नः कण्वं दशरश्रुमाहवे अग्निं वसिष्ठोऽहमते पुरोहितो मृळीकाय पुरोहितः श्रद्धयाग्निः समिद्धते श्रद्धया हूयते हविः श्रद्धां भगस्य मूर्धनिवदारेरयामति प्रियं श्रद्धेतरः प्रियं श्रद्धेतिरासः प्रियं
भोजेषु यज्जस्विदम् मामुदितम् कृधि यथा देवा असूरेषु श्रद्धा मुक्तेषु चक्रिरे एवम् भोजेषु यज्जस्वस्माकमुदितम् कृधि श्रद्धाम् देवा यजमाना वायुगो पामुपासते श्रद्धाम् हृदया अयागोत्रा श्रद्धया विन्दते वसु श्रद्धाम् प्रादर्भवामहे श्रद्धाम् मध्यन्दिनम् परि श्रद्धाम् सूर्यस्य निम्प्रति श्रद्धे श्रद्धावजेहनाः मेधामज्ञमङ्गीरसो मेधाम् भक्तर्षयो ददुः मेधामिन्द्रस्ताग्निश्च मेधाम् दादाददातुते मेधान्ते वरुणो राजा मेधाम् देवी सरस्वती मेधान्ते अश्विनौ देवा बाधत्ताम् पुष्करस्रजा या मेधा अप्सरस्सु गन्धर्वेषु जयन्मनाः देवीया मानुषी मेधा सा मामाविदता दिवा तन्मेनोक्तम् तत्रमताम् प्रकेयम् यदनुब्रुवे निशामदम् निशामहैमयव्रतम् सह व्रततु भूयासम् ब्रह्मणा सङ्गमेमहि शरीरम् मे विदर्शनम् वाङ्मे मधुमध्वाम् अरद्धमादसौ सूर्यो ब्रह्मणानेस्तस्कृतम् मे मा प्रहासीः मेधाम् देवीम् मनसा रेजमानाम् गन्धर्वजुष्टाम् प्रतीनोजुषस्व मह्यम् मेधाम् वदमग्नम् श्रियम् वदमेधावी भूयासमजराज विष्णो तदस्पतिमद्भूतम् प्रियमिन्द्रस्य काम्यम् परिम् मेधामयाशिषम् या मेधाम् देवगणाः विशरस्योपासते तया मेधया मे मेधाविनम् कुरु मेधाव्या अहम् सुमनाः सुप्रतीकः श्रद्धामनाः सत्यवदिस्सुसेवाः महायशाधारयिष्ठप्रभक्ता भूयासमस्ते सर्वजाः प्रयोगे साधयित्वा महानस्य मित्रघातो अद्भुतः न यस्य हन्यते सघातजीयते कदाचन स्वस्तिरा बृहस्पतिर्वृहस्पति मृदो भजी मृषेन्द्रः पुरयेतु नः सोमवाभयङ्करः विरक्षो विमृधो जहि विवृत्तस्य हनूरुज विमन्यमिन्द्रवृत्रहन्नमित्रस्याभिदासतः विनयेन्द्रमृधो जहि गीता यच्छ वृतन्यतः यो अस्माभिदासत्यधरम् रमया तमाः अपेन्द्रद्विषो मनो प्रतिज्ञासतो वधम्
विभन्योः शर्म यच्छवरीयो यवयाभधम् दीर्घयन्तीरभस्युभनिन्द्रम् जातमुपासते एतानासस्तुलीर्यम् त्वमिन्द्रवलादधितः सो जातवोजसः त्वम् वृषन् वृषेरसि त्वमिन्द्रादिवृद्धः अन्तरिक्षमनिरः उद्यामस्तभ्रावोजसा त्वमिन्द्रसरोजसभर्कम् बिभर्षिभाक्वोः भद्रम् सितारवोजसा त्वमिन्द्राभिभूरसि विश्वादातान्योजसा भुवा भवः सोमजेकेभ्यः पवते घृतमेकमुपासते येभ्यो मधुप्रधावधितान् श्रीदेवाभिगच्छतान् तपसाये अनाधृष्टास्तपसाये स्वर्जयोः तपोये चक्रिरे महस्तान् श्रीदेवाभिगच्छतान् ये युज्यन्ते प्रहरेषु शूरासो ये तनूत्यजाः ये वा सहस्रदक्षिणास्तान् श्रीदेवाभिगच्छतात् ये चित्पूर्वर्दसापहृतावानर्दावृधाः पितॄन्तपस्वतो यमतां श्रीदेवाभिगच्छतात् सहस्रनीताः कवयो ये गोपायन्ति सूर्यम् तपस्वतो यमतभोजा अपि गच्छतात् అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.